निच देवी मातरं त्रियं वातय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दात्योऽस्वान्विन्दीयं पुरुषानहं यः शुचिप्रयतो भूत्वा जुहुयादाज्वमन्वहं सक्तं पञ्चदशरसं च श्रीकामः सततं जपेत्। ये था श्री सूक्त मंत्र का पाठ।